श्रीमन्नारायण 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 नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण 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 नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण। बोलिए प्रेम से सत्यनारायण भगवान की जय, विष्णु भगवान की जय, वृंदावन बिहारी लाल की जय। अथ सत्यनारायण व्रत कथा। अथ प्रथमोऽध्यायः। एकदा मुनयः सर्वे सर्वलोकहिते रताः सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुः मनोरमाम्। एकदा मुनयः सर्वे सर्वलोकहिते रताः सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुः मनोरमाम्। तदन्तरे महातेजा व्यासशिष्यो महायशाः सूतः शिष्यगणैर्वृत्तः समायातो हरिं स्मरन्। सूतं चापि समालोक्य सर्वशास्त्रार्थपारगं मुनयः सर्वे समुत्तस्थुः शौनकाद्यास्तपोधना। सोऽपि सहसा भक्त्या मुनिन परं वैष्णवान् ननां दण्डवद्भूमौ सर्वधर्मविदाम्बरः। वरासने महाबुद्धिर्तैर्दत्तैर्मुनिसत्तमः उवास सदसो मध्ये सर्वः शिष्यगणैर्वृतः। तत्रोपविष्टं तं सूतं शौनको मुनिसत्तमः बद्धाञ्जलिरिमां वाचं प्रपच्छ विनयान्वितः। महर्षे वद सर्वज्ञ कलिकाले समागते केनोपायेन भगवन् हरिभक्तिर्भवेन्नम्। कलौ सर्वे भविष्यन्ति पापकर्म परायणाः वेदविद्याविहीनास्य तेषां श्रेयः कथं भवेत्। कलावन्नगताः प्राणा लोकाः स्वल्पायुषस्तथा निर्धनास्य भविष्यन्ति नानापीडा प्रपीडिता। प्रयाससाध्यं सुकृतं शास्त्रेषु प्रथितं द्विज तस्मात् केऽपि करिष्यन्ति कलौ न सुकृतं जना। सुकृतेषु विनष्टेषु
प्रवृत्ते पापकर्मणि सवंसाः प्रलयं सर्वे गमिष्यन्ति दुराशयाः स्वल्पश्रमैरल्प वित्तैरल्पकालेश्च सत्तम यथा भवेन्महत्पुण्यं तथा कथय श्रूतनः यस्योपदेशतः पुण्यं पापं वा कुरुते जनाः स तद्भागी भवेन्मर्त्य इति शास्त्रेषु निर्णयः पुण्योपदेशि सदयः कैतवैश्च विवर्जितः अपापो न विरोधी च चत्वारः केशवोपमाः ज्ञानं सम्प्राप्य संसारे यः परेभ्यो न यच्छति ज्ञानरूपी हरिस्तस्मै प्रसन्न इव नेक्षते ज्ञानरत्नस्य युक्तो यः परसन्तोषकृन्नरः स तु ज्ञेयः समग्रेण नररूपधरो हरि व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते त्वमेव मुनिसारदूल वेद वेदांगपारगा त्वदृतेन हि वक्तान्यो यतस्त्वं व्यासशिक्षितः सूत उवाच धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणिः यतः समस्तलोकानां हितमेच्छसि सर्वदा श्रेणुशौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते नारदेनैव सम्प्रोक्तः भगवान् कमलापतिः सुरर्षये यथैवाह तच्छृणुध्वं समाहिता इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रतकथायां प्रथमोऽध्यायः। सत्यनारायण भगवान की जय। अथ द्वितीयोऽध्यायः। एकदा नारदो योगी परानुग्रह कांक्षया पर्यटन विविधान् लोकान् मर्त्यलोकमुपागतः तत्र दृष्ट्वा जनाः सर्वे नानाक्लेशसमन्विता नानायोनिसमुत्पन्ना क्लिश्यन्ते पापकर्मभिः केनोपायेन चैतेषां दुःखनाशो भवेत् ध्रुवम् इति सञ्चित्य मनसा विष्णुलोकं गतस्तदा तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितं दृष्ट्वा तं देवदेवेशं स्तोतुं समुपचक्रमे नारद उवाच नमस्ते वाङ्गमनोतीत
रूपायानन्तशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने श्रुत्वा स्तोत्रं ततो विष्णुः नारदं प्रत्यभासत। श्रीभगवानुवाच किमर्थमागतोऽसि त्वं किन्ते मनसि वर्तते कथयस्व महाभाग तत्सर्वं कथयामि ते। नारद उवाच मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विता नानायोनिसमुत्पन्ना क्लिश्यन्ते पापकर्मभिः तत्कथं समयेन्नाथ लघुपायेन तद्वद तत्सर्वं श्रोतुमिच्छामि कृपास्ति यदि ते मयि। श्री भगवानुवाच साधु पृष्ठं त्वया वत्स लोकानुग्रह काञ्चया यत्कृत्वा मुच्यते मोहात् तच्छृणुस्व वदामि ते। व्रतमस्ति महत्पुण्यं स्वर्गे मर्त्ये च दुर्लभं तौ स्नेहान्मया विप्र प्रकाशः क्रियते धुना। सत्यनारायणस्यैव व्रतं सम्यग् विधानतः कृत्वा सद्यः सुखं भुक्त्वा परत्र मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यं नारदः पुनरब्रवीत्। नारद उवाच किं फलं किं विधानं च कृतं केनैव तद्व्रतं तत्सर्वं विस्तराद् ब्रूहि कदा कार्यं व्रतं प्रभो। श्री भगवानुवाच दुःखशोकादिशमनं धनधान्य विवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं। यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धा समन्वितः सत्यनारायणं देवं यजेच्चैव निशामुखे बान्धवैर्ब्राह्मणस्यैव सहितो धर्मतत्परः नैवेद्यं भक्तितो दद्यात् सपादं भक्तिसंयुतं रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा प्रसादं सर्वभक्ष्यानि चैकीकृत्य निवेदयेत् विप्राय दक्षिणां दत्त्वा कथां श्रुत्वा जनैः सह ततस्य बन्धुभिः सार्धं विप्राय प्रतिपादयेत् प्रसादं भक्षयेत् भक्त्या नृत्यगीतादिकं चरेत् ततस्य स्वगृहं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेत् ध्रुवम्। विशेषतः कलियुगे
नान्योपायोऽस्ति भूतले कथं सम्यक् प्रवक्ष्यामि कृतं येन पुरा मुने कश्चित् काशीपुरे रम्ये यासीत् विप्रोऽति निर्धनः क्षुधा तृष्णाकुलो भूत्वा नित्यं बभ्राम भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपेण प्रपच्छ द्विजमादरात् किमर्थभ्रमसे विप्र महिं नित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां यदि रोचते विप्र उवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं वै भ्रमे महिम् उपायं यदि जानासि कृपया कथय प्रभो वृद्धब्राह्मण उवाच सत्यनारायणो देवो वाञ्छितार्थफलप्रदः तस्य त्वं द्विजशार्दूल कुरुष्व व्रतमुत्तमम् यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विधानं च व्रतस्यापि विप्रायाभास्य यत्नतः सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत ततः प्रातः करिष्यामि ततः मनसि निश्चितम् इति संचित्य विप्रोऽसौ रात्रौ निद्रां न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्ये इति संकल्प्य भिक्षार्थमगमद्विजः तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत् सर्वदुःखैर्विनिर्मुक्तः सर्वसम्पत्समन्वितः स बभूव द्विजश्रेष्ठो व्रतस्यास्य प्रभावतः ततः प्रभृते काले च मासि मासि कृतं व्रतम् श्री भगवान् उवाच एवं नारायणस्येदं व्रतं ज्ञात्वा द्विजोत्तमः शतानंद ब्राह्मणस्य कुटुम्बैः पूजनम् सर्वपाप विनिर्मुक्तो दुर्लभं मोक्षमाप्नुयात् व्रतं चेदं यदा विप्रा पृथिव्यां सञ्चरिष्यति तदैव सर्वदुःखं च मनुजस्य विनश्यति इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां द्वितीयोऽध्यायः सत्यनारायण भगवान की जय। अथ तृतीयोऽध्यायः सूत उवाच एवं नारायणेनोक्तं नारदाय महात्मने मया तत्कथितं विप्र
किमन्यत् कथयामि ते। शौनक उवाच ततो विप्राद्व्रतं केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं प्रजायते। सूत उवाच छेनोध्वं मुनयः सर्वे तस्माद्येन कृतं भुवि एकदा स द्विजवरो निजवित्तानुसारतः बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः एतस्मिन्नेव काले तु काष्ठक्रेता समागमत्। वही काष्ठं च संस्थाप्य विप्रस्य मन्दिरं जयौ क्षुधया पीडितात्मा च विप्रं दृष्ट्वा तथाविधम् प्रणिपत्य द्विजं प्राह किमिदं क्रियते त्वया कृते किं फलमाप्नोति विस्तराद् वद मे प्रभो। विप्र उवाच सत्यनारायणस्येदं व्रतं सर्वेप्सितप्रदं दुःखशोकादिशमनं सर्वत्र विजयप्रदं यस्य प्रसादान्मे सर्वं धनधान्यादिकं महत् तस्य तद्वचनं श्रुत्वा काष्ठक्रेतातिहर्षितः पपौ जलं प्रसादं च भुक्त्वा तन्नगरं जयौ सत्यनारायणं देवं चिन्तयन् स्थिरमानसः काष्ठं विक्रयतो ग्रामे प्राप्यते चाद्य यद्धनं तेनैव सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति सञ्चेत्य मनसा काष्ठं धृत्वा तु मस्तके जगामनगरे रम्ये धनिनां यत्र संस्थितिः तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवानसौ ततः प्रसन्नहृदयः सुपक्वं कदलीफलम् शर्कराघृतदुग्धं च गोधूमस्य च चूर्णकं कृत्वैकत्र सपादं च गृहीत्वा स्वगृहं ययौ ततो बन्धून् समाहूय चकार विधिना व्रतं तद्व्रतस्य प्रसादेन धनपुत्रान्वितो भवत् इह लोके सुखं भुक्त्वा चान्ते सत्यपुरं ययौ अथान्यत् सम्प्रवक्ष्यामि शृणुध्वं मुनिसत्तमा। इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां तृतीयोऽध्यायः। सत्यनारायण भगवान की जय। अथ चतुर्थोऽध्यायः। श्रीसूतवाच आसीदुल्कामुखो नाम नृपतिर्वलिलाम्बरः जितेन्द्रियः सत्यवादी ययौ देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान् सन्तोषयत्सुधे
भार्या तस्य प्रमुग्धा च सरोजवदना सती भद्रशीला नदीतीरे सत्यस्य व्रतमाचरत् एतस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधनः रत्नाद्यै परिपूरित नावं संस्थाप्य तत्तीरे जगाम सततं प्रति दृष्ट्वा सव्रतिनं भूपं पप्रच्छ विनयान्वितः साधुरुवाच किमिदं कुरुषे राजन् भक्तियुक्तेन चेतसा प्रकाशं कुरु तत्सर्वं श्रोतुमिच्छामि साम्प्रतम् राजोवाच पूजनं क्रियते साधो विष्णुरतुलतेजसः व्रतं च स्वजनः सार्धं पुत्राद्यावाप्तिकाङ्क्षया प्रत्युवाच ततो नत्वा राजानं मधुरं वचः सर्वं कथय मे राजन् व्रतमेतत् करोम्यहम् ममापि सन्ततिर्नास्ति एतस्मज्जायते ध्रुवं ततो निवृत्य वाणिज्यात् सानन्दो गृहमागतः भार्यायै कथितं सर्वं व्रतं सन्ततिदायकं तदा व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् अल्पकाले गते तस्य भार्या लीलावती सती गर्भयुक्तानन्दचित्ता भवद्धर्मपरायणा पूर्णे गर्भे ततो जाता बालिका चाति निर्मला दिने दिने वर्धमाना शुक्लपक्षे यथा शशि ततो वणिक्सुतायाश्च जातकर्म समाचरत् नाम्ना कलावती चेति तन्नामकरणं कृतम् ततो लीलावती प्राह स्वामिनं मधुरं वचः करोसि न किमर्थं वै पुरा संकल्पितं व्रतं साधुर्वाच विवाह समये स्यात् करिष्यामि व्रतं प्रिये इति भार्यां समाश्वास्य जगाम नगरं प्रति ततः कलावती कन्या ववृधे पितृवेश्मनि दृष्ट्वा कन्यां ततः साधुर्नगरे सखिभिः सह मन्त्रयित्वा द्रुतं दूतं प्रेषयामास धर्मवित् विवाहार्थं च कन्याया वरं श्रेष्ठं विचारय तेनाज्ञप्तस्य दूतोऽसौ काञ्चनं नगरं ययौ तस्मादेकं वणिक्पुत्रं समादायागतो हि सः दृष्ट्वा तु सुन्दरं बालं वणिक्पुत्रं गुणान्वितं ज्ञातिभिर्बन्धुभिः सार्धं परितुष्टेन चेतसा दत्तवान् साधुराहूय
कन्यां तस्मै विधानतः ततो भाग्यवशात् तेन विस्मृतं व्रतमुत्तमम्। विवाहसमये तस्यास्तेन रुष्टो भवत्प्रभु। ततः कालेन नियतो निजकर्म विशारदः वाणिज्याकाङ्क्षया शीघ्रं जामात्रे सहितो वनिक्। रत्नसारपुरे रम्ये गत्वा सिन्धुसमीपतः वाणिज्यं करोत् साधुर्जामात्रा श्रीमता सह। एतस्मिन्नेव काले तु सत्यनारायणः प्रभो भ्रष्टप्रतिज्ञमालोक्य शापं तस्मै प्रदत्तवान्। दारुणं कठिनं चास्य महद्दुःखं भविष्यति। तस्मिन्नेव दिने राज्ञो धनमादाय तस्करः तेनैव वर्तमानयातः पृष्ठदेशे विलोकयन्। तत्पश्चाद्धावकान् दूतान् दृष्ट्वा भीतेन चेतसा धनं संस्थाप्य तत्रैव स तु शीघ्रमलक्षितः। ततो दूता समायाता यत्रासीत् सज्जनो वनिक्। दृष्ट्वा निपधनं तत्र बद्ध्वा नीतो वनिक्सुतौ। हर्षयुक्ता धावमाना उचुर्नृप समीपतः तस्करौ द्यौ समानीतौ विलोक्या ज्ञापय प्रभो। तेन ज्ञप्तस्ततः शीघ्रं दृढं बद्ध्वा तु तावुभौ स्थापयामास तौ दुर्गे कारागारे विचारतः। इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां चतुर्थोऽध्यायः। सत्यनारायण भगवान की जय। अथ पंचमोऽध्यायः। सूत उवाच मायया सत्यदेवस्य न श्रुतं च तयोर्वचः ततस्तयोर्धनं यच्च गृहीतं चन्द्रकेतुना। तच्छापाच्च तयोर्गेहे भार्या चैवातिदुःखिता चौरेणापहृतं सर्वं गृहे यच्च स्थितं धनम्। आधिव्याधिसमायुक्ता क्षुत्पिपासा समाकुला अन्नचिन्ता परा भूत्वा बभ्रां च गृहे गृहे। एवं कलावती कन्यां बभ्राम प्रतिवासरम्। एकस्मिन् दिवसे रात्रौ क्षुधार्ता द्विजमन्दिरम् गत्वा पश्यद्व्रतं तत्र सत्यनारायणस्य च उपविश्य कथां श्रुत्वा वरं प्रार्थितवत्यपि। प्रसादं भक्षणं कृत्वा ययौ रात्रौ गृहं प्रति। ततः लीलावती कन्या भर्त्सयामास तां भृशम्। पुत्री रात्रौ स्थिता कुत्र किं ते मनसि वर्तते
कन्या कलावती प्राह मातरं प्रतिसादरम् द्विजालये व्रतं मातर्दृष्टं वाञ्छितसिद्धिदं तच्छ्रुत्वा कन्यका वाक्यं व्रतं कर्तुं समुद्यतः सामुदातु वनिग्भार्या सत्यनारायणस्य च व्रतं चक्रे सैव साध्वे बन्धुभिः स्वजनः सह भर्तृजामातरौ क्षिप्र मा गच्छेतां निजाश्रमम् इति दिव्यं वरं बभ्रे सत्यदेवं पुनः पुनः अपराधं च मे भर्तुः जामातुः क्षन्तुमर्हसि व्रतेन च सन्तुष्टोऽसौ सत्यनारायणः प्रभो दर्शयामासु स्वप्नं हि चन्द्रकेतुं नृपोत्तमं वनिजौ मोचय प्रातः वन्दिनो नृपसत्तम देयं धनं च तत्सर्वं गृहीतं यत्त्वयानयौ न चेत्त्वां नाशयिष्यामि सराज्यधनपुत्रकम् एवमाभाष्य राजानं ध्यानगम्यो भवत्प्रभो ततः प्रभातसमये राजा च स्वजनः सह उपविश्य सभामध्ये प्राह मन्त्रिजनं प्रति बद्धौ महाजनौ शीघ्रं मोचयेद्यौ वनिसुतौ इति राज्ञो वचः श्रुत्वा मोचयित्वा महाजनौ समानीय नृपस्याग्रे प्राहुस्ते विनयान्वितः आनीतौ द्यौ वनिक्पुत्रौ मुक्तो निगडबन्धनात् ततो महाजनौ नत्वा चन्द्रकेतुं नृपोत्तमं स्मरन्तौ पूर्ववृत्तान्तं नो चतुर्भयविह्वलौ राजा वनिक्सुतौ वीक्ष्य वचः प्रोवाच सादरम् दैवात् प्राप्तं महद्दुःखम् इदानीं नास्ति ते भयं तदा निगडसन्त्यागं क्षौरकर्माद्य कारयत् वस्त्रालङ्कारकं दत्त्वा परितोष्य नृपस्यतौ पुरस्कृत्य वनिक्पुत्रौ वचसा तोषयद्भृशं पुरानीतं च यद्द्रव्यं द्विगुणीकृत्य दत्तवान् प्रवाच ततो राजा गच्छ साधो निजाश्रमम् राजानं प्रणिपत्याह गन्तव्यं त्वत्प्रसादतः इतयुक्त्वा तौ महावैश्यौ जग्मतुः स्वगृहं प्रति इति श्री स्कंदपुराणे रेवाखण्डे श्री सत्यनारायण व्रत कथायां पंचमोऽध्यायः। सत्यनारायण भगवान की जय। अथ षष्ठोऽध्यायः। सूत उवाच पूजां तु कृतवान् साधुः मङ्गलाचारपूर्विकां
ब्राह्मणेभ्यो धनं दत्त्वा तदा तु नगरं ययौ किञ्चिद् दूरं गते साधौ सत्यनारायणः प्रभो जिज्ञासां कृतवान् साधो किमस्थितो न स्थितं ततो महाजनौ मत्तौ हेलया च प्रहस्य वै कथं पृच्छसि भो दण्डिन् मुद्रां नेतुं किमिच्छसि लतापत्रादिकं चैव वर्तते तरणौ मम निष्ठुरं तद्वच श्रुत्वा सत्यं भवतु ते वचः लतापत्रादिकं चैव वर्तते तरुणौ मम निष्ठुरं तद्वचः श्रुत्वा सत्यं भवतु ते वचः एवमुक्त्वा गतः शीघ्रं दण्डितस्य समीपतः किञ्चिद् दूरं ततो गत्वा स्थितः सिन्धुसमीपतः गते दण्डिनि साधुश्च कृतनित्यक्रियस्तदा उत्थितां तरणिं दृष्ट्वा विस्मयं परमं ययौ दृष्ट्वा लतादिकं तत्र मूर्छितो न्यपतद्भुवि लब्धसंज्ञो वनिक्पुत्रो वृषं चिन्तापरोऽभवत् तदा तु दुहितुः कान्तो वचनं चेदमब्रवीत् किमर्थं क्रियते शोकः शापो दत्तस्य दण्डिना शक्यते तेन शरवं हि कर्तुं चात्र न संशयः अतस्तच्चरणं यामो वाञ्छितार्थो भविष्यति जामातुर्वचनं श्रुत्वा तत्सकाशं गतस्तदा दृष्ट्वा च दण्डिनं भक्त्या नत्वा प्रोवाच सादरम् क्षमस्व चापराधं मे यदुक्तं तव सन्निधौ एवं पुनः पुनर्नत्वा महाशोकाकुलो भवत् प्रोवाच वचनं दण्डे विलपन्तं विलोक्य च मारोदिः शृणु मे वाक्यं मम पूजा बहिर्मुखः ममेच्छया च दुर्बुद्धे लब्धं दुःखं मुहुर्मुहुः तच्छ्रुत्वा भगवद्वाक्यं स्तुतिं कर्तुं समुद्यतः साधुर्वाच त्वन्माया मोहिता सर्वे ब्रह्माद्यास्त्रिदिवौकसः न जानन्ति गुणं रूपं तवाश्चर्यमिदं प्रभो मूढोऽहं त्वां कथं जाने मोहितस्तव मायया प्रसीद पूजयिष्यामि यथा विभव विस्तरे पुरावृत्तं च तत्सर्वं त्राहि मां शरणागतं श्रुत्वा भक्तियुतं वाक्यं परितुष्टो जनार्दनः वरं च वाञ्छितं दत्त्वा तत्रैवान्तर्दधे हरिः ततो नावं समारुह्य दृष्ट्वा वित्तप्रपूरिताम् कृपया सत्यदेवस्य सफलं वाञ्छितं मम इतयुक्त्वा स्वजनैः सार्धं पूजां कृत्वा यथा विधिः
हर्षेण स भवत्पूर्णं सत्यदेव प्रसादतः नावं संयोज्य यत्नेन स्वदेशं गमनं कृतम् ततो जामातरं प्राह पश्य रत्नपुरीं मम दूतं च प्रेषयामास्य निजवित्तस्य रक्षकम् स दूतो नगरं गत्वा साधो भार्यां विलोक्य च प्रवाच वाञ्छितं वाक्यं नत्वा बद्धाञ्जलिस्तदा निकटे नगरस्यैव जामात्रा सहितो वणिक् आगतो बन्धुवर्गैश्च वित्तैश्च बहुभिर्युतः श्रुत्वा दूतमुखाद्वाक्यं महाहर्षवती सती सत्यपूजां ततः कृत्वा प्रोवाच तनुजां प्रति व्रजामि शीघ्रमागच्छ साधु सन्दर्शनाय च इति मातृवचः श्रुत्वा व्रतं कृत्वा समाप्य च प्रसादं च परित्यज्य गतासोऽपि पतिं प्रति तेन रुष्टो सत्यदेवो भर्तारं तरणिं तथा संहृत्य च जनैः सार्धं जले तस्याममज्जयत् ततः कलावती कन्या न विलोक्य निजं पतिम् शोकेन महता युक्ता रुदन्ती चापतद्भुवि दृष्ट्वा तथा विधां कन्यां विह्वलां बहुदुःखिताम् भीतेन मनसा प्राह किमाश्चर्यमिदं भवेत् चिन्त्यमानास्य ते सर्वे बभूस्तरिवाहका ततो लीलावती कन्यां दृष्ट्वा सा विह्वलाभवत् विललापाति दुःखेन भर्तारं चेदमब्रवीत् इदानीं नौकया सार्धं कथं सोऽभूदलक्षितः न जाने केन देवेन हेलया चैव तत्कृतं सत्यदेवस्य महात्म्यं ज्ञातुं वा केन शक्यते इत्युक्त्वा विललापैव ततस्य स्वजनैः सह ततो लीलावतीं कन्यां क्रोडे कृत्वा रुरोधः ततः कलावती कन्या नष्टे स्वामिनि दुःखिता गृहीत्वा पादुकां तस्यानुगन्तुं च मनो दधे कन्यायाश्चरितं दृष्ट्वा सभार्यः सज्जनो वनिक् अतिशोकेन सन्तप्तश्चिन्तयामास धर्मवित् हृतं वा सत्यदेवेन भ्रान्तोऽहं सत्यमायया सत्यपूजां करिष्यामि यथा विभवविस्तरे इति सर्वान् समाहूय कथितं च मनोरथम् नत्वा च दण्डवद्भूमौ सत्यदेवं पुनः पुनः ततस्तुष्टो सत्यदेवो दीनानां परिपालकः प्रवाच वचनं चैतत् कृपया भक्तवत्सलः त्यक्त्वा प्रसादं सा कन्यां पतिं दृष्टुं समागता
अतो दृष्टो भवत्तस्या कन्यकाया पतिर्ध्रुवं गृहं गत्वा प्रसादं च भुक्त्वा चायाति चेत् पुनः लब्धभर्तृसुता साधो भविष्यति न संशयः कन्यकातादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रमेव गृहं गत्वा प्रसादं च बुभोजसा तत्पश्चात् पुनरागत्य सा ददर्श निजं पतिम् ततः कलावती तुष्टा जगाद पितरं प्रति इदानीं च गृहं याहि विलम्बं कुरुषे कथम् तच्छ्रुत्वा कन्यकावाक्यं सन्तुष्टो भूद्वनिक्सुतः धनैर्बन्धुजनैः सार्धं जगाम निजे मन्दिरम् मासि मासि च संक्रान्तौ व्रतं कृत्वा यथाविधिः इहलोके सुखं भुक्त्वा चान्ते सत्यपुरं जयो अथान्यच्च प्रवक्ष्यामि श्रीनुध्वं मुनिसत्तमा इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां षष्ठोऽध्यायः। सत्यनारायण भगवान की जय। अथ सप्तमोऽध्यायः। सूत उवाच आसीतुङ्गध्वजो राजा प्रजापालन् तत्परः प्रसादं सत्यदेवस्य त्यक्त्वा दुःखमवापसः एकदा स वनं गत्वा हत्वा बहुविधान् पशून् आगत्य वटमूलं च दृष्ट्वा सत्यस्य पूजनं गोपाः कुर्वन्ति सन्तुष्टा भक्तियुक्ता सबान्धवा राजा दृष्ट्वा तु दर्पेण न गतो न ननामशः ततो गोपगणाः सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य भक्त्या सर्वे यथेप्सितम् इदं प्रसादं संत्यज्य राजा दुःखमवापसः तस्य पुत्रशतं नष्टं धनधान्यादिकं चयत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अतस्तत्रैव गच्छामि यत्र देवस्य पूजनम् इति संचित्या मनसा ययौ गोपालसन्निधौ ततोऽसौ सत्यदेवस्य पूजां गोपगणैः सह भक्तिश्रद्धान्वितो भूत्वा चकार विधिना नृपः सत्यदेव प्रसादेन धनपुत्रान्वितो भवत् इहलोके सुखं भुक्त्वा पश्चात् सत्यपुरं जयो या इदं कुरुते सत्याव्रतं परमदुर्लभं शृणोति च कथां पुण्यां भक्तियुक्तः फलप्रदाम् धनधान्यादिकं तस्य भवेत् सत्य प्रसादतः
दरिद्रो लभते वित्तं बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत सत्यमेव न संशयः इप्सितं च फलं भुक्त्वा चान्ते सत्यपुरं व्रजेत् इति वह कथितं विप्रा सत्यनारायण व्रतम् यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विशेषतः कलियुगे सत्यपूजा फलप्रदा केचित् कालं वदिष्यन्ति सत्यमीशं तमेव हि सत्यनारायणं केचित् सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेषामीप्सितप्रदः भविष्यति कलौ विष्णुः सत्यरूपी सनातनः य इदं पठते नित्यं शृणोति मुनिसत्तमाः तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः तस्य नश्यन्ति पापानि सत्यदेव प्रसादतः इति श्री स्कंदपुराणे रेवाखंडे श्री सत्यनारायण व्रत कथायां सप्तमोऽध्यायः सत्यनारायण भगवान की जय विष्णु भगवान की जय वृंदावन बिहारी लाल की जय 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 श्री राधे जय जय श्री राधे जय जय श्री राधे श्याम नमः पार्वती पतये हर हर महादेव हर हर महादेव हर हर महादेव।